वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकीर्त्य परमानन्दं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाक्षरमौल्यक्तान् तेषां के योगवित्तमान्। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयेऽप्यात् ते मे युक्तममाता एताक्षरमौल्यक्तं निर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमनं च कूटस्थं मचलं द्वयं संयेन्द्रियं ग्रामं सर्वज्ञ समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतात्मरताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सप्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येन योगेन ध्यायन्त उपासते तेषां समुद्धर्तां मृत्युसंस्कारसागरा भवानि न चिरत्पाता मय्यावेशितचेतसां मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छा धनञ्जय। समर्थोऽसि मुक्तो मे मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन्सीति ममाप्यसि